मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। रामान् इति रूपं सञ्जातम्। इदानीं रामेण इति रूपं भवति। रामेण इति रामेण इत्यत्र किं भवति? अग्रे सूत्रं वर्तते, राम इति वर्तते, तस्य टा इति प्रत्ययः भवति। तत्र टा इति प्रत्ययस्य तावत् टाङ् स्याः इति अवर्णान्तात् अङ्गात् परे विद्यमान टा इत्यस्य इन इति आदेशः भवति इति वक्ति। तत्र अवर्णान्तात् अङ्गादित्यस्ति। तत्र अङ्गं नाम किमिति न जानीमः। तदर्थम् अङ्गसंज्ञाविधानार्थम् इदं सूत्रम् आरभते इदानीं। यस्मात् प्रत्ययविधिस्तदादिप्रत्ययेऽङ्गम् इति इदं संज्ञाविधायकसूत्रम्। अनेन अङ्गसंज्ञा विधीयते। अत्र यस्मात् प्रत्ययविधिः तदादि प्रत्यये अङ्गम् इति पदच्छेदः एवं पञ्चपदात्मकं सूत्रं वर्तते इदं सूत्रम्। अत्र यस्मात् इत्यस्य प्रकृतिभूतात् इत्यर्थः। अर्थात् यस्मात् धातोः वा भवतु प्रातिपदिकाद् वा भवतु। अनन्तरम् अत्र प्रत्ययविधिः इत्यस्ति। अत्र यद्यपि प्रत्यय इति एकदा एव एकवारमेव अत्र वर्तते, परन्तु अद्याहारः क्रियते प्रत्ययः इति, अपरः प्रत्ययः इति अद्याहारः क्रियते। ततः एवं यस्मात् यस्य प्रत्ययस्य विधिः तस्मिन् प्रत्यये परे इति लभ्यते। तत्र तदादि इत्यस्ति। तदादि प्रत्ययस्य विधिः प्रत्ययविधिः। तदादि इत्यस्य एवं भवति विग्रहवाक्यं, तत् आदिः यस्य तत् तदादि। तत् नाम प्रकृतिरूपम् आदिः यस्य तत् इति बहुव्रीहिसमासः। अत्र तदादि इति नपुंसकलिङ्गनिर्देशात् शब्दस्वरूपम् इति अद्याहार्यं भवति। यथा अर्थवदधातुरप्रत्ययप्रातिपदिकम् इति सूत्रेपि शब्दस्वरूपं प्रातिपदिकसंज्ञम् इत्यादि तत्र उक्तं वर्तते, तद्वदेव। एवञ्च सूत्रार्थः इदानीम् एवं फलितः भवति। यः प्रत्ययः यस्मात् विधीयते तस्मिन् प्रत्यये परे तदादिशब्दस्वरूपम् अङ्गसंज्ञं स्यात् इति। इदानीं पश्यतु, उदाहरणं पश्यामश्चेत् राम ट इत्यस्ति। तृतीयाविभक्तौ प्रत्ययः ट इति प्रत्ययः। राम ट इत्यवस्थायां यः प्रत्ययः ट इति प्रत्ययः यस्मात् विधीयते, यस्मात् प्रातिपदिकात् अथवा शब्दस्वरूपात् प्रकृतिभूतात्, अर्थात् यस्माद् विधीयते, राम इत्यस्माद् विधीयते, तस्मिन् प्रत्यये परे ट इति प्रत्यये परे राम इति शब्दस्वरूपं, तदादिशब्दस्वरूपं नाम राम इति शब्दस्वरूपम् अङ्ग इति संज्ञं स्यात् इत्यर्थः भवति। अवगतं खलु? अत्र इदानीं दलकृत्यचिन्तनं करोति। भोः, यस्मात् प्रत्ययविधिस्तदादिप्रत्यये अङ्गम् इति, यद्यपि प्रत्यये इति द्विवारम् उक्तं वर्तते तत्र, तथा च तदादि इत्यस्ति पदं। तदादि इति सूत्रे मास्तु, तदादिग्रहणं मास्तु इति। तर्हि किं स्यात्? यस्मात् प्रत्ययविधिः तदङ्गम् इत्येव अस्तु इति पूर्वपक्षः। यदि एवं भवति चेत् तर्हि समाधानं तावत् एवं वक्तव्यं, भवामि भविष्यामि इत्यादौ समस्या स्यात् इति। तत् कथम् इत्युक्ते, भव भविष्य इत्यनयोः अङ्गसंज्ञा तावत् विद्यते।
तेषामपि अङ्गसंज्ञाविधानार्थं तदादि इति ग्रहणं कर्तव्यं, नो चेत् तदा समस्या स्यात्। तथा हि भू इति धातोः लट् प्रत्यये अर्थात् लट् लकारे मिप् इति प्रत्ययः भवति, उत्तमपुरुष एकवचनप्रत्ययः। मिप् प्रत्यये सति कर्तरि शपु इति शप् प्रत्ययः भवति। भू आ मि इत्यस्ति, तदा गुणः भवति सार्वधातुक आर्धधातुकयोः इति, तदा भो आ इति भवति। एचो यवायावः इति अवादेशः भवति चेत् भव मि इति भवति, भव मि इति। एवमेव भविष्यामि इत्यत्रापि भविष्य इति तावत् भूधातुः तत्र स्यतासील् लुटोः इति सूत्रेण स्या भवति, तदा भूस्या इडागमः भवति आर्धधातुकस्य इड्वलादेः इति, तदा भू ईस्या गुणः भवति, भो ईस्या अवादेशः भवति, भविष्य तत्र शत्वमपि भवति। तथा च भविष्य मि इत्यस्ति। तथा च अत्र अतो दीर्घो यङि इति सूत्रेण अतः अङ्गस्य दीर्घः स्यात् यङादौ तिङ् प्रत्यये इति वदति। तत्र अतः अङ्गस्य दीर्घः स्यादिति अङ्गस्य इत्युक्तत्वात् यदि अत्र सूत्रे तदादिग्रहणं न क्रियते तर्हि मिप् प्रत्ययः अर्थात् मिप् प्रत्ययः कस्मात् विधीयते, भू इत्यस्मात् विधीयते मिप् प्रत्ययः, न तु भविष्य इत्यस्मात्, न तु भव इत्यस्मात्। तथा च भूशब्दादेव मिप् इत्यस्य विधानात् मिप् प्रत्यये परे भू इति प्रकृतिमात्रस्य अङ्गसंज्ञा स्यात्, न तु भव इत्यस्य अथवा भविष्य इत्यस्य विकरणप्रत्ययविशिष्टस्य अङ्गसंज्ञा न स्यात्, तस्य अङ्गसंज्ञा न स्यात्। ततः अतो दीर्घो यङि इति सूत्रेण अतः अङ्गस्य इत्युक्ते भू इति अङ्गं वर्तते, न तु भव इति अङ्गं। तथा च अतः अङ्गम् एव नास्ति इति अदन्ताङ्गमेव नास्ति इति तत्र दीर्घः न स्यात्, भवामि इति दीर्घः न स्यात्, न श्रूयेत। एवं भविष्यामि इति दीर्घः न श्रूयेत। अतः तत्र किं कर्तव्यं, भवामि भविष्यामि इत्यादि रूपाणां सिद्ध्यर्थं तत्र तदादि इति ग्रहणं कर्तव्यं। कृते च इदानीं किं भवति इत्युक्ते सूत्रार्थः यः प्रत्ययः यस्माद् विधीयते तस्मिन् प्रत्यये परे तदादिशब्दस्वरूपं, तदादिशब्द तस्मिन् प्रत्यये परे तत् अङ्गसंज्ञं स्यादिति न, तदादिशब्दस्वरूपं। तदादिशब्दस्वरूपं नाम इदानीं यः प्रत्ययः मिप् प्रत्ययः यस्माद् विधीयते, भू इत्यस्माद् विधीयते, तस्मिन् प्रत्यये परे मिप् प्रत्यये परे तदादिशब्दस्वरूपं नाम तदेव आदिः, भू इति धातुः एव आदिः, यत् शब्दस्वरूपं वर्तते नाम भव इति शब्दस्वरूपम् अथवा भविष्य इति शब्दस्वरूपं, तस्य अङ्गसंज्ञा भवति इत्यर्थः भवति। इदानीं दीर्घः भवति, अतः अत्र तदादि इत्यस्य ग्रहणं कर्तव्यम् इत्यर्थः। अनन्तरं सूत्रे विधि इति शब्दः वर्तते, यस्मात् प्रत्ययः विधीयते इति तत्र व्याख्यानं कृतं वर्तते। यस्मात् यः प्रत्ययः यस्मात् विधीयते इति, विधीयते इति मास्तु, यस्मात् यः प्रत्ययः परत्वेन श्रूयते इत्येव अस्तु, विधीयते इति मास्तु, श्रूयते इति। तदा तदादिशब्दस्वरूपं तस्मिन् प्रत्यये परे अङ्गसंज्ञं स्यात् इति एतेनैव सिद्धे विधिग्रहणं किमर्थं क्रियते। इदानीं राम इत्यस्य तावत् यः प्रत्ययः टा इति प्रत्ययः परत्वेन श्रूयते राम इत्यस्मात्, तदादिशब्दस्वरूपं नाम अस्य सम्पूर्णस्य राम इत्यस्य वा अथवा भवामि भविष्यामि इत्यत्र भव भविष्य इत्यादीनामपि किं भवति, अङ्गसंज्ञा भवति, दीर्घादिकं भवत्येव। अतः विधीयते इति किमर्थं वक्तव्यम् इति चेत्, भोः पश्यतु, यदि अत्र विधीयते इति न वदामः तर्हि इदं शब्दः वर्तते, इदं शब्दः
इदं परिमाणम् अस्याः इत्यर्थे इदं शब्दात् वतु प्रत्ययः भवति. इदं शब्दात् वतु प्रत्ययः. ततः इदं वतुप् इत्यस्ति. इदं वतुप् इति. वतुप् इत्यत्र वस्य वकारस्य वतुप् इत्यत्र वत् इति तिष्ठति. वत् इति. वत् इत्यत्र वकारस्य घः इति घ प्रत्यय अर्थात् गकारादेशः भवति. तदा घत् इति भवति. घत् इति. तस्यापि किं भवति इत्युक्ते घ इत्यत्र घकारस्य आयनेयी पडकचगानां प्रत्ययादीनाम् इत्यादि सूत्रेण घ इत्यस्य इय इति आदेशः भवति. इय इति आदेशः. तदा किं भवति इयत् इति भवति. इयत् इति. इयत्. तथा च वतुप् गत्वा इयत् इति तिष्ठति प्रत्ययः. तथा च इदम् इति शब्दः वर्तते. इदम् इयत् इत्यस्ति. इदम् इयत् इत्यवस्थायां किं भवति इदं शब्दस्य इदमः ईश् इति सूत्रेण इदं शब्दस्य सम्पूर्णस्य ईश् इत्यादेशः. कुतः षित्वात् अनेकाल् षित् सर्वस्य इति षित्वात् सम्पूर्णस्य आदेशः भवति. तथा च इदमः ईश् इति सूत्रेण सम्पूर्णस्य इदं शब्दस्य ईश् आदेशः भवति. तथा च इयत् इत्यभवत्. इयत् इति. इयत् इत्यवस्थायां तत्र किं भवति इयत् इत्यत्र इयत् इत्यस्ति खलु सः प्रत्ययः एव. परन्तु इयत् इत्यत्र यस्येति च इति सूत्रेण ईकारस्य लोपः भवति. तथा च ईकारस्य लोपे कृते सति इयत् इत्येव तिष्ठति. इयत् इत्यवस्थायां तत्र स्त्रीत्वविवक्षायां नीप् इति कश्चन प्रत्ययः भवति. तथा च इयति इति रूपं भवति. इदानीं स्त्री इयति इत्यस्ति. स्त्रीशब्दः. स्त्रीशब्दस्य परे इयति इत्यस्ति. स्त्री इयति अर्थात् इयं स्त्री एतावत् परिमाणा वर्तते इति वदनकाले स्त्री इयति इति. स्त्री इयति इत्यत्र यद्यपि इयति इति प्रत्ययः एव इयति इति. कुतः तत्र इदं शब्दः गतः एव. परन्तु तत् इयति इति प्रत्ययः प्रयोगमपि अर्हति. तथा च स्त्री इयति इत्यवस्थायां स्त्रीशब्दात् परत्र इयत् इति प्रत्ययः श्रूयते. इदानीं श्रूयते. यदि वयम् अत्र विधीयते इति व्याख्यानं न कुर्मः तर्हि यः प्रत्ययः यस्मात् परत्वेन श्रूयते अर्थात् स्त्रीशब्दात् परत्वेन श्रूयते अतः स्त्रियाः इति किञ्चित् सूत्रं वर्तते. स्त्रियाः इति सूत्रेण किं वदति स्त्री इत्यत्र रेपात् परे विद्यमान ईकारस्य इयङ् इति आदेशः वक्ति. इयङ् इति आदेशः. तथा च कदा इत्युक्ते अजादौ प्रत्यये परे इति. तथा च अजादौ प्रत्यये परे तत्र किं स्यात् स्त्री इत्यस्मात् अङ्गात् परे इकारस्य सत्वात् अजादिप्रत्ययसत्वात् तत्रापि इयङ् इत्यादेशः स्यात्. इयङ् आदेशे कृते सति स्त्री इयति इति न तिष्ठेत. परन्तु न तिष्ठति परन्तु अन्यदेव रूपं भवति. अतः तच्च नेष्टम् अस्माकम्. अतः किं कर्तव्यम् अत्र विधीयते इति वक्तव्यं. विधिग्रहणं कर्तव्यं. सूत्रे विधिग्रहणे कृते तु यः प्रत्ययः यस्मात् विधीयते तदादिशब्दस्वरूपम् इति सूत्रार्थः सम्पद्यते. अतः इदानीं तावत् इदं शब्दात् वतु प्रत्ययः विहितः वर्तते न तु स्त्रीशब्दात् विहितः वर्तते. अतः इयति इति परे स्त्रीशब्दस्य अङ्गसंज्ञा न भवति. अङ्गसंज्ञायाः अभावात् तत्र इयङ् इति प्रत्ययः इयङ् इत्यादेशः अपि न भवति इत्यर्थः. एवञ्च स्त्री इयति इत्यत्र इयङ् वारणाय सूत्रे विधिग्रहणं कर्तव्यम् इत्यर्थः भवति. अवगतं वा? अनन्तरं प्रत्यय इति ग्रहणं कृतं वर्तते. प्रत्यय इति सूत्रे प्रत्यये परे इति किमर्थम् इति. प्रत्यये इति पदग्रहणं न भवति चेत् तदा
यस्मात् प्रत्ययविधिः तदादिशब्दस्वरूपम् अंगसंज्ञं स्यात् इति सूत्रार्थः भवति। एवं सति तदा किं स्यात् देवदत्तः ओदनम् अपाक्षीत् इत्यस्ति प्रयोगः। देवदत्तः ओदनम् अपाक्षीत् इति प्रयोगः वर्तते। एवं सति किं स्यात् तदा देवदत्तः ओदनम् इत्यनयोः विद्यमानं सुपं निमित्तीकृत्य, देवदत्तः इत्यत्र सुप्रत्ययः वर्तते, ओदनम् इत्यत्रापि सुप्रत्ययः वर्तते, अनयोः विद्यमानं सुपं निमित्तीकृत्य अपाक्षीत् इत्यत्र लुङ् पर्यन्तम् अंगसंज्ञा भवति। कथमित्युक्ते इदानीं सूत्रार्थः कथं वर्तते, इदानीं यः प्रत्ययः यस्मात् प्रत्ययविधिः तदादिशब्दस्वरूपम् अंगसंज्ञं तस्मिन् प्रत्यये परे इति नास्ति। तथा च यः प्रत्ययः इत्युक्ते देवदत्तः एवं ओदनम् इत्यत्र विधीयमान सुप्रत्ययो वा अम्प्रत्ययो वा स्वीकरोतु। प्रत्ययः यस्मात् विधीयते अर्थात् देवदत्त ओदनम् इत्यस्मात् विधीयते तदादिशब्दस्वरूपं नाम देवदत्तः ओदनम् अपाक्षीत् इति शब्दस्वरूपं स्यात्। एवं सति तर्हि अपाक्षीत् इत्यत्र यद्यपि तत्र पचधातोः तावत् किं भवति, लुङ् लकारे अट् इति आगमः भवति। लुङ् लङ् लुङ् अडुदात्तः इति। तथा च तत्र अट् आगमः कुत्र स्यात् इदानीं तदादिशब्दस्वरूपं नाम देवदत्तः ओदनम् अपाक्षीत् इत्यत्र देवदत्त इति शब्दस्वरूपं भवति। तथा च सर्वं शब्दस्वरूपं भवति। तथा च दकारात् पूर्वमेव अडागमः स्यात्। अदेवदत्तः ओदनं पाक्षीत् इत्यादि अनिष्टं रूपं संजायेत। तन्निवारणार्थं तस्मिन् प्रत्यये परे तदादिशब्दस्वरूपमिति। अर्थात् देवदत्तः ओदनम् अपाक्षीत् इत्यत्र सुप्रत्ययं निमित्तीकृत्य पूर्वं तावत् सम्पूर्णस्य तदादिशब्दस्वरूपस्य उक्तवन्तः। इदानीं तथा नास्ति। तस्मिन् प्रत्यये परे तदादिशब्दस्वरूपम् अर्थात् तस्मिन् प्रत्यये परे तदादिशब्दस्वरूपम् इत्युक्ते सुप् प्रत्यये परे तदादिशब्दस्वरूपं केवलं देवदत्त इत्येव भवति, न तु देवदत्तः ओदनम् अपाक्षीत् इत्यादि शब्दस्वरूपं भवति। अतः अत्र प्रत्यये इति प्रत्ययग्रहणं, प्रत्यये परे इति ग्रहणं कर्तव्यम् इति सूत्रार्थः सम्पद्यते। एवं दलकृत्यचिन्तनं भवति। अनन्तरम् अङ्गस्य इत्यधिकारसूत्रं भवति। अनन्तरं रामेण इति रूपमपि भवति इति एतावदलं श्वः कुर्मः। भवतु वा? श्रूयते? श्रूयते भोः? आम्, अद्य अलं श्वः करोमि। भवतु।